देवीमाहात्म्यं पदन्नाम् अध्यायम् बालरे विद्युदिमिन्दुकिरीडां तुङ्गकुजं नयनत्रययुक्तां वरदां वरदाशपाशा भीतिकरां प्रभजे भुवनेशी ऋषिरुवाजा देव्या हवे तत्र महासुरेन्द्रे स्तां कात्यायनीं तुष्टुरिष्टाभान् विकासि वक्ताब् विकासिदाशा देवि प्रपन्नार्ति हरे प्रसीद प्रसीदमादर्जगदोऽखिलस्य प्रसीदविश्वेशरिपाहिं त्वमीशरीदेविचराचरस्य आधारभूता जगदस्त्वमेका महीस्वरूपेण यदस्तिदासि अवां स्वरूपस्ति दयादयैद आप्यायदे कृष्णमलङ्घ्यवीर्ये त्वं वैष्णवीशक्तिरनन्दवीर्या विश्वस्य बीजं परमासि माया सम्मोहितं देवि समस्तमेदत् त्वं वै प्रसन्ना भुविमुक्तिहेतु विद्या समस्ता सव देवि भेदा श्रियः समस्ता सकला जगत्सु त्वयै गया पूरिदमम्बयैद काते देवी स्वर्गमुक्तिप्रदायिनी तुं स्तुदास्तु का वा യാ ബുദ്ധിപേണ ജനസഹി സംസ്ഥി സ്വർഗവർഗതേ ദീ നായ നമോസ്തു കലാ കാഷ്ടാതിരുപേണ പരിണാമ പ്രദി വിശ്വസ്യോപരോ ശക്തി നാരായണി സർവമംഗളമംഗല്യേ शिवे सर्वार्थसाधिये शरण्ये त्र्यम्भे गौरी नारायणि नमोस्तु दे सृष्टिस्थितिविनाशाना शक्तिभूते सनातनी गुणाश्रये गुणमये नारायणि नमोस्तु दे शरणागत दीनार्त परित्राणपरायणे सर्वस्यार्ति हरे देवि नारायणि नमोऽस्तु ते हंसयुक्तविमानस्थे ब्रह्माणि